ओम नमो भगवते वासुदेवाय। श्री गुरुभ्यो नमः। दशकं वर्तते। वैकुण्ठवर्धित भगवत्प्रसादात् अम्बोजयुनिरसुजत्किरजीवदेहान् स्थासूनि बुरहमयानि तथातिरश्चां जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्त्रिमतिरागविकोपभीते अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्धां तामसपदार्थविधानधूना तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत्ससर्जमनसासनकं सनन्दं भूयः सनातनं नीचं सनत्कुमारं ते सृष्टिकर्मणि कुतेन नियुज्यमानास् त्वत्पादभक्तिरसिका च बुभुर्नवाणी तावत्प्रकोपमुदितं प्रतिरुद्धतोऽस्य भ्रुमध्यतो जनिरुडो भवदेकदेश नामानि मे कुर्वदानि च हाविरञ्चे यादवरुरोदति दतेन स रुद्रनामा एकाद्वशाद्वयतया च विभिन्नरूपं रुद्रं विदाय दयितावनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणीता प्राह प्रजाविरचनाय च सादरं तं रुद्राभिसृष्टभयतामुतिरुद्रसङ्ग सम्पूर्यमाण भुवनत्रयविदितचेता मामा प्रजा सुजतपश्चरमङ्गलाये याचष्टतं कमलभूर्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिस् तत्राङ्गिराकृतुमुनिकुलः कुलस्य अङ्गादजायत भुगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन्भवदङ्घ्रिदासः धर्माधिकान् विसुजन्मतकर्दमं च वाणीं विदाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनुजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुरान् निवहानपि सर्वविद्या कुर्वन् निजाननगणा च पुराणमोऽसौ पुत्रेषु तेषु विनिधाय ससर्गबुद्धिम् अप्राप्नुकं तव पदाम्बुजमाश्रितोऽभूत् जाह्नवीपायमतदेहमजो विभज्य श्रीपुंसभावमपजन्मनु तद्बभूभ्यां ताभ्यां च मानुषकुलानि विवर्धय त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान् सर्वत्र